एकत्रिंशः सर्गः सर्गं 31 श्रीरामवृत्तान्तकथनम्। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः संश्रवे मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन् महायशाः। राजर्षीणां गुणश्रेष्ठः तपसाचर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले। अहिंसारतिरक्षुद्रो घृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः। पार्थिवव्यञ्जनैर्युक्तः पृथुश्रीपार्थिवर्षभः पृथिव्यां चतुरन्तायां विश्रुतः सुखदः सुखी। तस्य पुत्रः प्रियो ज्येष्ठः ताराधिपनिभाननः रामो रामविशेषज्ञः श्रेष्ठः सर्वधनुष्मतां। रक्षिता स्वस्य वृत्तस्य स्वजनस्य च रक्षिता रक्षिता जीवलोकस्य धर्मस्य च परन्तपः। तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः सभार्यः सह च भ्रात्रा वीरः प्रव्राजितो वनं। तेन तत्र महारण्ये मृगयां परिधावता राक्षसा निहता शूरा बहवः कामरूपिणः। जनस्थानवधं श्रुत्वा हतौ च खरदूषणौ ततस्त्वमर्षापहृता जानकी रावणेन तु। वञ्चयित्वा वने रामं मृगरूपेण मायया समार्गमानस्तां देवीं रामः सीतामनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरम्। ततः स वालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत् कपिराज्यं तत् सुग्रीवाय महाबलः। सुग्रीवेणापि सन्दिष्टा हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः। अहं सम्पाति वचनात् शतयोजनमायतम् अस्या हेतोर्विशालाक्ष्याः सागरं वेगवान् प्लुतः। यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अस्रौषं राघवस्याहं सेयमासादिता मया। विररामैव मुक्त्वासौ वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता। ततः सा वक्रकेशान्ता सुकेशीकेशसंवृतम् उन्नम्य वदनं भीरुः शिंशुपावृक्षमैक्षत। निशम्य सीता वचनं कपेश्च दिशश्च सर्वाः प्रतिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति। सातिर्यगूध्वं च तथाप्यधस्तान् निरीक्षमाणा तमचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं सूर्यमिवोदयस्तम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 31 सर्गः।